श्रीमद्भगवद्गीता। ॐ नमो भगवते वासुदेवाय। प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुजुषवः। मामकः पाण्डवंशैव किं कुर्वन्तः सञ्जयः। सञ्जय उवाच धृतराष्ट्र पाण्डवानीकं गृहं युयुधनस्तथा। आश्चर्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्येत्तं पाण्डवपुत्राणामाश्चर्यं महतीं समं। बृहद्द्रुपदपुत्रेण तव शेषेण धीमता। अतः भीम अर्जुन समायुधि। यो युधानो विराटैश्च द्रुपदैश्च महारथः। धृष्टकेतुः सकितानः काशीराजैश्च विजयवान्। पुरोजितः कुन्तीभुजैश्च शैवैश्च नरपुङ्गवः। युधामनुश्च विक्रान्तो उत्तमौजाश्च विजयवान्। सुभद्रो द्रुपदेयैश्च सर्व एव महारथः। अस्माकं तु विशिष्टाजे तान्नियुध्यते। नायका मम सैन्यैश्च संयत्तं तानब्रवीते। भवान् भीष्मैश्च कर्णैश्च एतैश्च समितिज्ञः। अश्वत्थामा विकर्णैश्च सौम्यदत्ते जयद्रथः। अन्ये च बहवः शूरा महर्षयः त्यक्तजीवितः। नानाशस्त्रप्रहरणः सर्वे युद्धविशारदः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम्। अपर्याप्तं तदस्मै तेषां बलं भीमाभिरक्षितम्। अयज्ञेषु च सर्वेषु यथाभागमवस्थितः। भीष्ममेवाभिरक्ष्यन्तो भवन्तो सर्व एव हि। तस्य स जनयन् हर्षं कुरुविद्धः पितामहः। सिंहनादं विनादयिष्यो शङ्खं दध्मो प्रतापवान्। ततः शङ्खैश्च भेदैश्च प्रणवान् खगोमुखः। सहसैवाभिहन्तो सन्तोषः सर्वस्थो मूलभवत्। ततः सेतु हयूयुक्ते महते सन्दने स्थितौ। पाण्डवः सैव दिव्यशङ्खोपदध्मतुः। प्रंसजन्यं हृषीकेशो देवदत्तं धनञ्जयः। पौण्ड्रं दधिमो महाशङ्खं भीमकर्मा विकूदरः। अनन्तं विजयं राजा कुन्तीपुत्रो युधिष्ठिरः। नकुलः सहदेवैश्च सुगुहमणिपुस्तकौ। काशैश्च परमेशः सह शिखण्डिश्च महारथः। धृष्टद्युम्नो विराटैश्च शैत्यकीष्ठपराजितः। द्रुपदो द्रुपदेयैश्च सर्वशः पृथिवीपते।
सोपदैश महाबाहो शङ्खानुदग्मो पीठक सघसुधात्ररष्टानं हृदयानि व्यदरय नभैश्च पृथिवी शैव तोमूलो अभ्युदयन् अथ व्यवस्थितान् दृष्टा धातरास्थानकपिध्वजः प्रवृत्तिशस्त्रसम्पाते धनुर्दैन्यपाण्डवः ह्रीश्रीकेशोत्रदा वाक्यमिदमाह महीपते अर्जुन उवाच सेनायोरुभयोर् मध्ये रथं स्थापयाम्यहर्षित यावदेतन्निरीक्ष्येऽहं युद्धकामानवस्थितान्